पञ्चदश सर्गः सीतोपलम्भः स वीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीम् सर्वाम् तामन्ववैक्षत सन्तानकलताभिश्च पादपैरुपशोभिताम् दिव्यगन्धरसोपेताम् सर्वतः समलम् कृताम् ताम् स नन्दनसङ्काशाम् मृगपक्षिभिरावृताम् हर्म्यप्रासादसम्बाधाम् कोकिलाकुलनिस्वनाम् काञ्चनोत्पलपद्माभिः वापीभिरुपशोभिताम् बह्वासनकुथोपेताम् बहुभूमिगृहायुताम् सर्वर्तुकुसुमैरम्याम् फलबद्भिश्च पादपैः पुष्पितानामशोकानाम् श्रिया सूर्योदयप्रभाम् प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत निष्पत्रशाखाम् विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशः चित्रैः पुष्पावतंसकैः आमूलपुष्पनिचितैः अशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीम् कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशप्रभया तेषाम् प्रदीप्त इव सर्वतः पुन्नागाः सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शातकुम्भनिभाः केचित् केचिदग्निशिखोपमाः नीलाञ्जननिभाः केचित् तत्राशोकाः सहस्रशः नन्दनम् विविधोद्यानम् चित्रम् चैत्ररथम् यथा अतिवृत्तमिवाचिन्त्यम् दिव्यम् रम्यम् श्रियावृतम् द्वितीयमिव चाकाशम् पुष्पज्योतिर्गणायुतम् पुष्परत्नशतैश्चित्रम् पञ्चमम् सागरम् यथा सर्वर्तु पुष्पैर्निचितम् पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानम् रम्यम् मृगगणैर्द्विजैः अनेकगन्धप्रवहम् पुण्यगन्धम् मनोरमम् शैलेन्द्रमिव गन्धाढ्यम् द्वितीयम् गन्धमादनम् अशोकवनिकायाम् तु तस्याम् वानरपुङ्गवः स ददर्शाविदूरस्थम् चैत्यप्रासादमुच्छ्रितम् मध्ये स्तम्भसहस्रेण स्थितम् कैलासपाण्डरम् प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षूंषि द्योतमानमिव श्रिया विमलम् प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् ततो मलिनसंवीताम् राक्षसीभिः समावृताम् उपवासकृशाम् दीनाम् निःश्वसन्तीम् पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् मन्दम् प्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धाम् धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीताम् क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्काराम् विपद्मामिव पद्मिनीम् व्रीडिताम् दुःखसन्तप्ताम् मरिम्लानाम् तपस्विनीम् ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीम् दीनाम् कृशामनशनेन च शोकध्यानपराम् दीनाम् नित्यम् दुःखपरायणाम् प्रियम् जनमपश्यन्तीम् पश्यन्तीम् राक्षसीगणम् स्वगणेन मृगीम् हीनाम् स्वगणाभिवृतामिव नीलनागाभया वेण्या जघनम् गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुखार्हाम् दुःखसन्तप्ताम् व्यसनानामकोविदाम् ताम् समीक्ष्य विशालाक्षीम् अधिकम् मलिनाम् कृशाम् तर्कयामास सीतेति
कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वतीं प्रभया देवीं सर्वा वितिमिरादिशः तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन शिखामिव विभावसोः तां स्मृतिमिव सन्दिग्धां ऋद्धिं निपतितामिव विहतामिव च श्रद्धाम् आशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव रामोपरोधव्यथितां रक्षोहरणकर्षिताम् अबलां मृगशाबाक्षीं वीक्षमाणां समन्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्त्राक्षिपक्ष्मणा वदनेनाप्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां धीनां मण्डनार्हाम् अमण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृताम् तस्य सन्दिदिहे बुद्धिः मुहुः सीतां निरीक्ष्यतु आम्नायानामयोगेन विद्यां प्रशिथिलामिव दुःखेन बुबुधे सीतां हनुमान् अनलङ्कृतां संस्कारेण यथा हीनां वाचमर्थान्तरं गतां तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि गात्रशोभीन्यलक्षयत् सुकृतौ कर्णवेष्टौ च श्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहं यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि तान्यहं नोपलक्षये यान्यस्यानावहीनानि तानीमानि न संशयः पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि विचित्राणि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरम् तथापि नूनं तद्वर्णं तथा श्रीमद्यथेतरम् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रनष्टापि सती यास्य मनसो न प्रणश्यति इयं सा यत्कृते रामः चतुर्भिः परितप्यते कारुण्येनानृशंस्येन शोकेन मदनेन च स्त्रीप्रनष्टेति कारुण्यात् आश्रितेत्यानृशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा रूपम् तस्येयम् असिते क्षणा अस्या देव्या मनस्तस्मिंस्तस्य चास्याम् प्रतिष्ठितम् तेनेयम् स च धर्मात्मा मुहूर्तमपि जीवति दुष्करम् कृतवान् रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहम् न शोकेनावसीदति एवम् सीताम् तदा दृष्ट्वा
हृष्टः पवनसम्भवः जगाम मनसा रामम् प्रशशंस च तम् प्रभुम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे सीतोपलम्भो नाम 15 सर्गः।